नमस्ते प्रिय प्रेक्षकः। अतः श्रीमद वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायस्य समुद्धृतः षट्चत्वारिंशत् श्लोकः अहमत्र पठामि। तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मदोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भव अर्जुन। अतः श्लोकस्य पदच्छेदः तपस्विभ्यः अधिकः योगी ज्ञानिभ्यः अपि मदः अधिकः कर्मिभ्यः च अधिकः योगी तस्माद् योगी भव अर्जुन। अनन्तरम् अन्वयः योगी तपस्विभ्यः अधिकः ज्ञानिभ्यः अपि अधिकः कर्मिभ्यः च योगी अधिकः इति मदः तस्माद् अर्जुन योगी भव। अन्ते सारांशश्च भगवान् कृष्णः अर्जुनं प्रति इत्थम् उपदिशति। ध्यानयोगी तपस्विभ्यः ज्ञानिभ्यश्च श्रेष्ठः भवति इति मे मतं। सः कर्मिणाम् अधिकः श्रेष्ठः उत्तमश्च भवति। अतः भो अर्जुन त्वं ध्यानयोगी भव इति प्रस्तुतश्लोकद्वारा श्री भगवान् कृष्णः अर्जुनं प्रति उपदिशति इति श्लोकस्य आशयः। धन्यवादः।